एतानि वाक्यार्घ्यात्मनीयं स्नानीयं पुनरात्मनीयानि जलेवादोद्भवोदेपुरुषः पादोषेह भवद्गुणः ततो भगवान् विक्रामक्षासन नाशने आदि गुरवे नमः परं गुरवे नमः परात्पर गुरवे नमः सद्गुरुनाथाय नमः जलं समर्पयामि पयस्नानं दिव्यन्तरिक्षे पयोधाः पैर्मतीः परमगुरवे नमः सद्गुरुनाथाय नमः पयस्नानं समर्पयामि शुद्धोदकस्नानं समर्पयामि दधिस्नानम् ओम मातर भूर्भुवस्मात् सद्गुरुनाथाय नमः परमगुरवे नमः परमेष्टिगुरवे नमः सद्गुरुनाथाय नमः दधिस्नानं समर्पयामि दधिस्नानान्ते पुनः शुद्धोदकस्नानं प्रथमे स्नानाबाहुव्यां पूर्णाहुताभ्यां शुद्धोदकस्नानं समर्पयामि शुद्धोदकस्नानान्ते घृतस्नानं भवदभसाम्बदा भावानः विवदान्तर्भुजः विरसिद्धाः दिशः परिशादिशः बुद्धिसमधिश विद्याः स्वाहा ओम गुरवे नमः परं गुरवे नमः परमेष्टि गुरवे नमः सद्गुरुनाथाय नमः घृतस्नानं समर्पयामि घृतस्नानान्ते पुनः शुद्धोदकस्नानं समर्पयामि ओम शुद्धवारः दुर्वन्दवारो मणिवारकास्मिनः श्वेतः श्वेताक्षोरुद्राय पदपदय कर्णान्यामा अवरुद्धारुद्राय मधुक्षरन्ति सिन्धाः माध्वीरः धन्वोखधीः मदरुत्तमुदोधस मधुमुत्तारधिपद्मो रजः मधुधूरस्वनः पिता मधुमान्नो वनस्पतिर्मधुमा अतिगोर्जः माध्वीर्गावे भवन्तनः भूर्भुवस्वः सद्गुरुनाथाय नमः मधुस्नानं समर्पयामि मधुस्नानान्ते पुनः शुद्धोदकस्नानं प्रथमे गुणार्बाहुव्यां पूर्णाहुताभ्यां शुद्धोदकस्नानं समर्पयामि शुद्धोदकस्नानान्ते शर्करास्नानम् ओम आदागोरसमुद्रय सद्गोहूर्जयसन्तगो समाहितम् अदागोरसुर्यदोरसुतं गृह्णामितममुपयां गृहीतासेन्द्रायत्वादितं गृह्णामि खद भोरेन्द्रायत्वादिष्टतमं पूर्वस्वः सद्गुरुनाथाय नमः शर्करास्नानं समर्पयामि पुनः शुद्धोदकस्नानं स्नापयामि पंचामृतस्नानं समर्पयामि पंचामृतस्नानान्ते पुनः शुद्धोदकस्नानः प्रथमेस्मिनापाहुव्यां पूष्णाहुताभ्यां शुद्धोदकस्नानं समर्पयामि गन्धर्वागणत्वामीन्द्रत्वां बृहत्पदेः दामोदर जयमो राज विघ्नानिक्ष्मादमुच्येत सद्गुरुनाथाय नमः गन्धस्नानं समर्पयामि पुनः शुद्धोदकस्नानं स्नापयामि प्रविदुः प्रथमेस्मिनापाहुव्यां पूष्णाहुताभ्यां शुद्धोदकस्नानं समर्पयामि शुद्धोदकस्नानान्ते सुगन्धिस्नानं शुद्धोदकस्नानं समर्पयामि भोगसत्त्वाकविदुः प्रथमेस्मिनापाहुव्यां पूष्णाहुताभ्यां शुद्धोदकस्नानं समर्पयामि
स्नानम् ॐ माताः बलनिर्जा अपरा अभुतमाजाश्च रुक्मिणीः स्नानान्ते पुनः सिद्धोदकस्नानं समर्पयामि शुद्धोदकस्नानान्ते भस्मस्नानम् ॐ मात्यायुधं जमर्देः कृष्यायुधं कृष्यायुधं दन्नो अस्त्यायुधं स्वः सद्गुरुनाथाय नमः भस्मस्नानं समर्पयामि पुनः शुद्धोदकस्नानं स्नापयामि देवस्यत्वा सवितुः प्रथमेतनोर्बाहुभ्यां पूजनोहस्ताभ्यां कर्पूरस्नानं कर्पूरगौरं करुणावतारं सञ्चारसारं हृदयेन्द्रहारं सदा वदन्तं हृदयारविन्दे भवं भवानी सहितं नमामि कर्पूरस्नानं समर्पयामि पुनः शुद्धोदकस्नानं स्नापयामि देवशर्वादविदुः प्रथमेतनोर्बाहुभ्यां पूजनोहस्ताभ्यां सद्गुरुनाथाय नमः तीर्थोदकस्नानं समर्पयामि तीर्थोदकस्नानान्ते पुनः शुद्धोदकस्नानं समर्पयामि